श्री शिवानन्द लहरी। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपःफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवनशिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्द स्फुरदनुभवाभ्यां नतिरियं गलन्ती शम्भो त्वच्चरितसरित किल्बिषरजो दलन्ती दिकुल्या सरणिषु पतन्ती विजयतां दिशन्ती संसारभ्रमणपरितापोपशमनं वसन्ती मच्चेतो ह्रदभुवि शिवानन्दलहरी। त्रयी वेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदाः न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनाम् अपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्बोजभजनं। स्मृतौ शास्त्रे वैद्ये शकुनकविता गानपणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिः भवति मयि कोऽहं पशुपति पशुं मां सर्वज्ञ प्रतितकृपया पालय विभो। घटो वा मृत्पिण्डोऽप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किङ्घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोः भज परमसौख्यं व्रजसुधीः। मनस्ते पादाब्जे निवसतु वचस्तोत्रपणितौ करौ चाभ्यर्चायां श्रुतिरपि कथा कर्णनविधौ। तव ध्याने बुद्धिः नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः। यथा बुद्धिशुक्तौ रजतमिति काचाश्मणिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णा सुसलिलं तथा देवभ्रान्त्या भजति भवदन्यं जडजनो महादेवेशं त्वां मनसि च नमत्वा पशुपते। गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्तं जडमतिः। समर्प्यैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जनैह न जानाति किमहो। नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं। सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी विकारासक्तं चेत् हृदयमिह किं तेन वपुषा। वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। गुहायां गेहे वा बहिरपि वने वा दृशिकरे जले वा वह्नौ वा वसतु वसते किं वद फलं सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्दं परमकृपया पातुमुचितं। मदन्य को दीनः तव कृपणरक्षाति निपुणः त्वदन्य को वा मे त्रिजगति शरण्य पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवणमियं बन्धुसरणिः। उपेक्षा नो चेत् किं न हरसि भवद्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान्। शिरस्तद्वै दात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करणकमुखे नैव लुलितं। विरिञ्चिर्दीर्घायुः भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं सकलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशद कृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः। फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं। कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पाणां श्रेणिः निजकनकमाणिक्यमकुटैः। त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः। कियद्वा दाक्षिण्यं तव शिवमदाशा च कियति कदा वा मद्रक्षां वहसि करुणा पूरितदृशा। दुराशा भूयिष्ठे दुरधिपगृहद्वारकटके दुरन्ते संसारे दुरितनिलये दुःखजनके। मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्था खलु वयम्। सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशाशाका स्वटति जटिते स्वैरमभितः। कपालिन् भिक्षो मे हृदय कपिमत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां। स्मरारि मच्चेतः स्फुटपटकुटीं प्राप्य विशदां जयस्वामिन् शक्त्या सख शिवगणैः सेवितविभो। प्रलोभाद्यैरर्थहरणपरतन्त्रो धनिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते। इमं चेतश्चोरं कथमिह सखे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विदित्वं विष्णुत्वं दिशसि खलु तस्या फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सखे शङ्कर विभो। कदा वा कैलासे कनकमणिसौधे सखगणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः। स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलिभिः मदकलमहोक्षस्य ककुदी स्थितं नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं कण्डपरशुम्।